अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः। द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते
सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नॄणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः। ॐ द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्ता यत्रयनिवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो
नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेयप्रीत्यर्थे नामपरायणे विनियोगः। द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै। लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः निष्कलङ्को निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराणपुरुषो नघः अपारमहिमानन्तो ह्याद्यन्तरहिताकृतिः संसारवनदावग्नि भवसागरतारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः
सर्वपापक्षयकरस्ता यत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नामरूपक्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षणसम्पूर्ण सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहारः सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्धविमोचनः विश्वम्भरो विश्वनाथो जगन्नाथो जगत्प्रभुः नित्यं पठति यो भक्त्या सर्वपापैः प्रमुच्यते सर्वदुःखप्रशमनौ सर्वारिष्टनिवारणौ भोगमोक्षप्रदौ नॄणां दत्तसायुज्यदायकौ पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अस्य दत्तात्रेय अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः श्रीदत्तात्रेयो देवता अनुष्टुप् छन्दः श्रीदत्तात्रेय प्रीत्यर्थे नामपरायणे विनियोगः द्रां द्रीं द्रूं द्रैं द्रौं द्रः इति करहृदयादिन्यासौ ध्यानं दिगम्बरं भस्मविलेपिताङ्गं चक्रं त्रिशूलं डमरुं गदां च पद्माननं योगिमुनीन्द्रवन्द्यं ध्यायामि तं दत्तमभीष्टसिद्ध्यै लमित्यादि पञ्चपूजाः ॐ अनसूयासुतो दत्तो ह्यत्रिपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यं शान्तोदान्तः कृपानिधिः भक्तप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेषु भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो व्ययो हरिः सच्चिदानन्दः सर्वेषु योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धसुलभो भक्तवाञ्छितदायकः एकोनेको हृद्वितीयो निगमागमपण्डितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदः शाश्वताङ्गो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमङ्गलदायकः
నిష్కలంకో నిరాభాసో నిర్వికల్పో నిరాశ్రయః పురుషోత్తమో లోకనాథః పురాణపురుషో నఘః అపారమహిమానంతో హ్యాద్యంతరహితాకృతిః సంసారవనదావగ్ని భవసాగరతారకః శ్రీనివాసో విశాలాక్షః క్షీరాబ్దిశయనోచ్యుతః సర్వపాపక్షయకరస్తా యత్రయ నివారణః లోకేశః సర్వభూతేషు వ్యాపకః కరుణామయః బ్రహ్మాదివందితపదో మునివంద్యః స్తుతిప్రియః నామరూపక్రియాతీతో నిస్పృహో నిర్మలాత్మకః మాయాధీశో మహాత్మా చ మహాదేవో మహేశ్వరః వ్యాఘ్రచర్మాంబరధరో నాగకుండలభూషణః సర్వలక్షణసంపూర్ణ సర్వసిద్ధిప్రదాయకః సర్వజ్ఞః కరుణాసింధుః సర్పహారః సదాశివః సహ్యాద్రివాసః సర్వాత్మా భవబంధవిమోచనః విశ్వంభరో విశ్వనాథో జగన్నాథో జగత్ప్రభుః నిత్యం పఠతి యో భక్త్యా సర్వపాపైః ప్రముచ్యతే సర్వదుఃఖప్రశమనం సర్వారిష్టనివారణం భోగమోక్షప్రదం నృణాం దత్తసాయుజ్యదాయకం పఠంతి యే ప్రయత్నేన సత్యం సత్యం వదామ్యహం పఠంతి యే ప్రయత్నేన సత్యం సత్యం వదామ్యహం ఇతి బ్రహ్మాండపురాణే బ్రహ్మనారద సంవాదే శ్రీదత్తాత్రేయ అష్టోత్తర శతనామస్తోత్రం సంపూర్ణం.